नमः। ॐ ऐं ह्रीं श्रीं पञ्चतन्मात्रसायकायै नमः। ॐ ऐं ह्रीं श्रीं निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डलायै नमः। ॐ ऐं ह्रीं श्रीं चम्पकाशोकपुण्डाकसौगन्धिकलसत्कचायै नमः। ॐ ऐं ह्रीं श्रीं कुरुविन्दमणिश्रेणीकनत्कोटीरमण्डितायै नमः। ॐ ऐं ह्रीं श्रीं अष्टमी चन्द्रविभ्राजहरिकस्तनशोभितायै नमः। ॐ ऐं ह्रीं श्रीं मुखचन्द्रकलङ्काभद्रनाभिविशेषकायै नमः। ॐ ऐं ह्रीं श्रीं मदनस्मरमाङ्गल्यगृहतोरणशैलिकायै नमः। ॐ ऐं ह्रीं श्रीं वक्रलक्ष्मीपरीवाहचलन्मीनाभलोचनायै नमः। ॐ ऐं ह्रीं श्रीं नवचम्पकपुष्पा